तन च कठिन। धन्यवाद महोदय। सर्वेभ्यो नमो नमः। मम नाम संजीवनी गोरे। अहं महाराष्ट्रराज्ये कोल्हापुरनगरे निवसामि। प्रारम्भे अहम् उत्तरप्रदेशसंस्कृतसंस्थानस्य कृते धन्यवादं करोमि। मह्यं संस्कृत बहु रोचते, अतः चिरकालात् संस्कृत शिक्षितुम् इच्छामि स्म। एकस्मिन् दिने मम सखी माम् उत्तरप्रदेशसंस्कृतसंस्थानस्य आन्लैन् कक्षायाः विषये उक्तवती। तदा अहं बहु आनन्दं प्राप्नोमि स्म। अहमपि कक्षायां प्रवेशं कृतवती। आरम्भे अहं किमपि ज्ञातुं न शक्नोमि, परन्तु कक्षायां महोदयः बहु सम्यक्तया पाठयति, बोधयति च। 6 मासतः अहं संस्कृतकक्षां कुर्वन् अस्मि। अतः अहं किञ्चित् संस्कृतसम्भाषणं कर्तुं प्रयासं करोमि। उत्तरप्रदेशसंस्कृतसंस्थानं संस्कृतशिक्षणस्य बहु उत्तमं सम्यकं च कार्यं करोति। एतेन माध्यमेन अस्माकं कृते लाभाः भवति। अस्माकं कर्तव्यमस्ति यत् अस्माभिः संस्कृतस्य प्रसाराय कार्यं करणीयम्। अहं प्रत्येकस्मिन् मासे त्रिसहस्राख्यः योजनं करोमि। पुनः एकवारम् उत्तरप्रदेशसंस्कृतसंस्थानस्य कृते बहुशः धन्यवादं व्याहरामि। धन्यवादः। जयतु भारतं, जयतु संस्कृतं। नमः। बहुशः धन्यवादाः। बहु सुन्दरं शोभनम्। इदानीं सः समयः समागतः यस्य वयं प्रतीक्षारताः। अस्मिन् कार्यक्रमे महता सौभाग्येन समायाताः संस्कृतविद्वांसः, सकलगुणनिधयः, संस्कृताय समर्पिताः आचार्याः, रामानुज महाभागाः अत्र विराजमानाः सन्ति। तान् महोदयान् अहं प्रार्थयामि यत् अस्माकं मार्ग प्रशस्ति कर्तुं स्वीयैः आशीर्वचोभिः अस्मान् अभिषिञ्चन्तु इति। श्रीमन्तः रामानुज महाभागाः। सर्वेभ्यः नमो नमः। गंगातरंग समीचीनम्। सर्वेभ्यः नमो नमः। महता सौभाग्येन भवतां सर्वेषाम् अद्य अत्र दर्शनं भवति। सविता मौर्य, दीपमाला भगिनी, श्री सोमदत्त द्विवेदी महोदय, राजन दुबे महोदय, ओमदत्त द्विवेदी महोदयः बहु सम्यक् सञ्चालनं करोति सम्प्रति। सर्वे शिक्षकाः सम्यक्तया अध्यापनं कृतवन्तः। तस्य परिणामः दृश्यते। यतोहि यथा एका भगिनी राजस्थानात् या आसीत्, तया यदुक्तं तत् श्रुत्वा प्रतीतं यत् अध्ययनं बहु सम्यक्तया कृतं। तथा च महाराष्ट्रस्य या माताजी आसीत्, आसीत् न अस्ति इदानीं, तया यदुक्तं एतत् श्रुत्वा प्रतीयते यत् बहु महता श्रमेण अध्यापनं जातमस्ति। प्रात्यक्षिकं पाठनं तु समीचीनं भवति, सा समस्या नास्ति, परञ्च ऑनलाइन माध्यमेन पाठनं बहु दुष्करं भवति। संस्कृतस्य पाठनं ऑनलाइन माध्यमेन बहु दुष्करम् अस्ति। अस्माकं या व्यवस्था अस्ति संस्कृत संभाषणस्य, सा व्यवस्था अस्ति किं नाम प्रात्यक्षिक पाठन विधि। वस्तु दर्शनम् इत्यादिकं कारयित्वा एव पाठनं भवति। लेखनी इति
दृष्ट्वा जनाः लेखनी इति वदन्ति। यदा पुरतः छात्राः भवन्ति तदा तु सम्यक्तया अवगमनं भवति। यदा पुरतः न भवन्ति, पृष्ठे भवन्ति, इत्युक्ते ऑनलाइन माध्यमेन भवन्ति, तदा तु महत् कष्टकरं कष्टसाध्यं कार्यम् एतत्। तथापि अस्माकम् उत्तरप्रदेश संस्कृत संस्थानम् एतत् कार्यं करोति। श्रीमन्तः परमपूज्य योगी आदित्यनाथ जी महाराज महाभागाः एतत् कार्यं कारयन्ति इति उत्तरप्रदेशवासीनां सौभाग्यमेव। सन्ताः यदा विराजन्ते तदा तो सर्वाः समस्याः समाप्ताः भवन्ति। तो उत्तरप्रदेशस्य सिंहासने एकः सन्तः, तस्य परिणामः दृश्यते। कल्पना अपि न आसीत् यत् ऑनलाइन संस्कृतमपि गृहं गृहं गमिष्यति। काश्यां काशी हिंदू विश्वविद्यालयस्य पुरतः एकः स्तम्भः अस्ति, प्रचारस्तम्भः। तत्र लिखित्वा आगच्छति, ट्रैफिक रूल इत्यादिकं लिखित्वा आगच्छति। तथा च यदा निर्वाचनं प्रचलति स्म तस्मिन् काले निर्वाचन विषयी वार्ताः आगच्छन्ति स्म। तत्र एकं दृश्यं दृष्टं। किं दृष्टं? तत्र संस्कृत माध्यमेन लिखित्वा आगच्छति स्म। एकविंशति मई दिनांके भवन्तः सर्वेपि मतदानं कुर्वन्तु इति लिखित्वा तत्र आगच्छति स्म। तद् दृश्यं दृष्ट्वा हृदये यः सन्तोषः आगतः तस्य कल्पनामपि वयं कर्तुं न शक्नुमः। एतदेव तु अस्माकं स्वप्नमासीत्। संस्कृतं यस् उदाहरणार्थं काशी इत्यस्य यद् विमानपत्तनम् अस्ति तत्र संस्कृतमाध्यमेन प्रसारणं भवति। किं विमानं कदा आगतं, कदा प्रस्थानं करिष्यति इति तत्र प्रचारः संस्कृतेन अपि भवति। कथं जातम् एतत् सर्वं? यतोहि तत्रापि संस्कृतज्ञाः सन्ति, अतः एतत् शक्यं। नो चेत् समस्या आसीत्, कोऽपि कर्तुं न इच्छति स्म। इदानीं भवन्तः सर्वे त्रिभाषा फार्मूला इति पश्यन्तु। तत्र किम् अस्ति? कोऽपि ऋषिकेशं गतवान् अस्ति वा? ऋषिकेशं यदा गच्छन्ति तत्र एकं रेलस्थानकम् अस्ति, तस्य नाम अस्ति योगनगरी ऋषिकेश। तस्य नाम तत्र कथं लिखितम् अस्ति? योगनगरी ऋषिकेशः। बनारस रेलस्थानकस्य नाम भवन्तः दृष्टवन्तः स्युः, तत्रापि लिखितम् अस्ति बसः, वाराणसी। इदानीं संस्कृतमाध्यमेनापि रेलस्थानकानां नामानि लिखन्ति जनाः। भवन्तः कुत्रापि गच्छन्तु, इदानीं यदा कस्यापि योजनायाः प्रचारः भवति चेत् तत्रापि त्रिभाषा फार्मूला मध्ये प्रथमं तु हिंदी भवति, द्वितीयम् आङ्ग्लभाषा, तृतीयं संस्कृतं भवति।
इदानीमेतत् जातं, कथं जातं? यतोहि इदानीं योजना निर्माण कार्ये ये जनाः निरताः सन्ति तेऽपि संस्कृतज्ञाः सन्ति। भाषा समिति मध्ये अस्माकं चमूकृष्ण शास्त्री वर्याः सन्ति, तस्यापि प्रभावः इदानीं दृश्यते सकले भारते। एतदर्थं वदामि, संस्कृतस्य स्वर्णिम दिनानाम् आगमनं तदा एव भवितुं शक्नोति यदा संस्कृतज्ञाः सर्वत्र भविष्यन्ति। बहूनां मनसि चिन्तनं भविष्यति यत् किमर्थं संस्कृतज्ञाः सर्वत्र भवेयुः, संस्कृतं सर्वत्र किमर्थम् आवश्यकम्, एवमेव कार्यं सम्यक्तया प्रचलति खलु, का समस्या? भवन्तः भारतस्य इतिहासं पश्यन्तु। इतिहासस्य स्वर्णयुगं किम्? भारतीय इतिहासस्य स्वर्णकालः कः? कोऽपि जानाति स्वर्णकालः? गोल्डन टाइम ऑफ इंडियन हिस्ट्री। भारतीय इतिहास का स्वर्ण युग गुप्त कालः एव कथ्यते। गुप्त कालः भारतीय इतिहासस्य स्वर्ण कालः इति कथ्यते। तस्मिन् काले का भाषा आसीत्? भवन्तः सम्यक्तया अनुशीलनं कुर्वन्तु, चिन्तनं कुर्वन्तु चेत् प्रतीयते तस्मिन् काले या राष्ट्रभाषारूपेण संस्थापिता भाषा आसीत् सा संस्कृत भाषा आसीत्। मेहरावली, देहल्याम् एकं स्थलम् अस्ति मेहरावली, इदानीं कुतुब मीनार यत्र स्थितम् अस्ति, तत्र भवन्तः यदि दर्शनं कर्तुं गच्छन्तु, द्रष्टुं गच्छन्तु, आलमगीर मस्जिद एतस्मिन् परिसरे एव सः स्तम्भः अस्ति, लौहस्तम्भः, एकः लौहस्तम्भः। तत्र ब्राह्मी लिप्या एकः लेखः लिखितः अस्ति। तस्मिन् लेखे किम्? ब्राह्मी लिप्या लिखितः लेखः संस्कृत भाषायाम् अस्ति। कस्य कालस्य लेखः? तस्मिन् काले के जनाः आसन्? तो जनाः वदन्ति वाराह मिहिरस्य तत्र साधनास्थली। एतस्मात् प्राक् अपि तत्र बहु अनुसन्धान कार्यं प्रचलति स्म। तत्र लिखितम् अस्ति। मया एकवारं तत्र चित्र इत्युक्ते वीडियो निर्माणम् अपि कृतम् अस्ति। तत्र सम्यक्तया बोधितवान् अपि अस्मि किं किम् अत्र लिखितम् अस्ति एतस्मिन् प्रचारफलके, इत्युक्ते शिलालेखे। तो तस्मिन् काले संस्कृतम् अस्माकं राष्ट्रभाषारूपेण संस्थापिता। प्रयाग प्रशस्तिः प्रयागराजे स्थितम् अस्ति। प्रतिष्ठानपुर झूंसी इति स्थानम् अस्ति। तत्रापि प्रयाग प्रशस्ति मध्ये या भाषा वर्तते सा संस्कृत भाषा। एतस्य अभिप्रायः एषः एव अस्ति, समग्रे विश्वे संस्कृतम् एका एव भाषा अस्ति या प्राचीन कालात् अद्य पर्यन्तं स्वरूपे स्थिता अस्ति। तस्याः यत् मूल रूपम् आसीत् तस्मिन् मूले अद्यापि सा स्थिता। एतस्य अभिप्रायः अस्ति, अस्माकं संस्कृतं भारतीय संस्कृतेः आधारभूता भाषा विद्यते। चाणक्येन कथितं यत् राष्ट्र विनाशार्थं भवान् यत् कार्यं कर्तुम् इच्छति चेत् करोतु। राष्ट्र विनाशार्थं प्रथमं कार्यं किं? सः वदति प्रथमं कार्यं संस्कृति विनाशः। संस्कृतिः समाप्ता चेत् राष्ट्रं समाप्तम्। भवन्तः चिन्तनं कुर्वन्तु, पाकिस्तानमपि भारतस्य एव अङ्गभूतः एव आसीत्। 1947 के पहले पाकिस्तान में